Hare Krishna. Today we will be learning further shlokas from Srimad Bhagavatam. We have finished important verses up to Canto 10. So today we will commence Canto 11. All of you repeat after me. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Maharaj Nimi meets the 9 Yogendras. Chapter 2, 11.2.37. Bhayam Dvitiya Abhiniveshataha Syat Ishat Apetasya Viparyayaha Asmritihi Tat Mayaya Ataha Buddha Abhajet Tam Bhaktya Ekaya Isham Guru Devata Atma. Let us see the translation. Fear arises when a living entity misidentifies himself as the material body because of absorption in the external illusory energy of the Lord. When the living entity thus turns away from the Supreme Lord, he also forgets his own constitutional position as a servant of the Lord. This bewildering, fearful condition is affected by the potency for illusion called Maya. Therefore, an intelligent person should engage unflinchingly in the unalloyed devotional service of the Lord under the guidance of a bona fide spiritual master, whom he should accept as his worshipable deity and as his very life and soul. So let us learn line by line. भयं द्वितीयाभिनिवेशतः स्यात् It is Dvitiya and Abhiniveshata Syat. Okay. So I am combined and saying once more. Bhayam Dvitiya Abhiniveshata Syat. Ishad Apetasya Viparyayo Smritihi. ईशाद अपेतस्य विपर्ययो स्मृतिः तन्माययातो बुध आभजेत् तम् तन्माययातो बुध आभजेत् तम् One more time. Tanmayayato Buddha abhajetam. Bhaktyai
भक्त्यैका येषां गुरुदेवतात्मा भक्त्या गुरुदेवतात्मा ने येषां बोल दिया है, इट इज येषम. ओके. भक्त्यैक येषं गुरुदेवतात्मा. दो लाइन. भयं द्वितीयाभिनिवेशत स्याद् ईशाद् अपेतस्य विपर्ययो स्मृतिः. तन्मायया तो बुध आभजेत्तं भक्त्यैकयेषं गुरुदेवतात्मा. पूरा श्लोक ध्यान से सुनकर अच्छी तरह से दोहराना. भयं द्वितीयाभिनिवेशत स्याद् ईशाद् अपेतस्य विपर्ययो स्मृतिः. तन्माययातो बुध आभजेत्तं भक्त्यैकयेषं गुरुदेवतात्मा. भयं द्वितीयाभिनिवेशतस्याद् विपर्ययो स्मृतिः. तन्माययातो बुध आभजेत्तं भक्त्यैकयेषं गुरुदेवतात्मा. Now let us learn this in the tune. भयं द्वितीयाभिनिवेशत स्याद् भयं द्वितीयाभिनिवेशतस्यात् भयं द्वितीयाभिनिवेशत स्याद् ईशादपेतस्य विपर्ययो स्मृतिः. ईशादपेतस्य विपर्ययो स्मृतिः. ईशादपेतस्य विपर्ययो स्मृतिः. ईशादपेतस्य विपर्ययो स्मृतिः. तन्मायया तो बुध आभजेत्तं तन्माययातो बुध आभजेत्तं तन्मायया तो बुध आभजेत्तं तन्माययातो बुध आभजेत्तं भक्त्यैकयेषं गुरुदेवतात्मा. भक्त्यैकयेषं गुरुदेवतात्मा. भक्त्यैकयेषं गुरुदेवतात्मा. Two lines together. भयं द्वितीयाभिनिवेशत स्याद् ईशादपेतस्य विपर्ययो स्मृतिः. ईशातप्तस्य विपर्ययो स्मृतिः. भयं द्वितीयाभिनिवेशत स्याद् ईशादपेतस्य विपर्ययो स्मृतिः. भयं विपर्ययो स्मृतिः. तन्मायया तो बुध आभजेत्तं
तं भक्त्यैकयेशं गुरुदेवतात्मा तन्मायायतो दैककेशं गुरुदेवदात्मा तन्माययातो बुध आभजेत्तं भक्त्यैकयेशं गुरुदेवतात्मा तन्मायायातो बुधा आयकेशं गुरुदेवदात्मा पूरा श्लोक भयं द्वितीयाभिनिवेशतः स्याद् ईषादपेतस्य विपर्ययो स्मृतिः तन्माययातो बुध आभजेत्तं भक्त्यैकयेषां गुरुदेवतात्मा ईशातप्तस्य विप्रययो स्मृतिः तन्मायायतो भक्तैककेशं गुरुदेवदात्मा One more time. भयं द्वितीयाभिनिवेशतः स्याद् ईषादपेतस्य विपर्ययो स्मृतिः तन्माययातो बुध आभजेत्तं भक्त्यैकयेशं गुरुदेवतात्मा भयं Next verse 11.2.40 एवं व्रतः स्वप्रिय नाम कीर्त्य जात अनुरागः धृतचित्तः उच्चैः हसति अतो रोदिति रौति गायति उन्मादवत् नृत्यति लोकबाह्यः ट्रांसलेशन देखेंगे By chanting the holy name of the Supreme Lord, one comes to the stage of love of Godhead. Then the devotee is fixed in his vow as an eternal servant of the Lord, and he gradually becomes very much attached to a particular name and form of the Supreme Personality of Godhead. As his heart melts with ecstatic love, he laughs very loudly or cries or shouts. Sometimes he sings and dances like a madman, for he is indifferent to public opinion. Let us sing in the tune. एवं व्रतस्वप्रिय नाम कीर्त्या एवं व्रतस्वप्रिय नाम कीर्त्या
जातानुरागो धृतचित्त उच्चैः जातानुरागो धृतचित्त उच्चैः जातानुरागो धृतचित्त उच्चैः जातानुरागो धृतचित्त उच्चैः हसत्यथो रोदिति रौति गायति रोधिरौति गायति हसत्यतो रोदिति रौति गायति हसत्यतो रोधिरौति रोधिरौति गायति गायति उन्मादवन् नृत्यति लोकबाह्यः उन्मादवन् नृत्यति लोकबाह्यः उन्मादवन् नृत्यति लोकबाह्यः उन्मादवन् नृत्यति लोकबाह्यः दो लाइन एक साथ एवं व्रतस्व प्रिय नाम कीर्त्या रागो धृत चित्त उच्चैः एवं व्रतस्व प्रिय नाम कीर्त्या जातानुरागो धृत चित्त उच्चैः स्वप्रियनामया हसत्यतो रोदिति रौति गायति उन्मादवन् नृत्यति लोकबाह्यः असत्यतो रोतिरौति उन्मादवान् नृत्यति लोकबाह्यः हसत्यतो रोदिति रौति गायति उन्मादवन् नृत्यति लोकबाह्यः असत्यतो रोधिरौति गायति उन्मादवन् नृत्यति लोकबाह्यः एवं व्रत स्वप्रिय नाम कीर्त्या जातानुरागो धृतचित्त उच्चैः हसत्यतो रोदिति रौति गायति उन्मादवन् नृत्यति लोकबाह्यः एवं वृत्तस्वप्रियनाम कीर्त्या अनुरागो धृतचित्त उच्चैः रोतिरौति गायति उन्मादवन् नृत्यति लोकबाह्यः One more time. एवं व्रतस्व प्रिय नाम कीर्त्या जातानुरागो धृतचित्त उच्चैः हसत्यतो रोदिति रौति गायति उन्मादवन् नृत्यति लोकबाह्यः एवं प्रियनाम कीर्तया माधवं नृत्यति हरे कृष्णा। आज सीखा हुआ श्लोक दोनों एक बार रिवाइज होगा मेरे से। ऑल ऑफ यू लिसन। माताजी श्लोका नंबर 11.2.37 भयं द्वितीयाभिनिवेशतः स्याद् ईशादपेतस्य विपर्ययो स्मृतिः
तन्माययातो बुध आभजेत्तं भक्तैकयेशं गुरुदेवतात्मा 11.2.40 एवं व्रतस्वप्रियनाम कीर्त्या जातानुरागो धृतचित्त उच्चैः हसत्यतो रोदिति रौति गायति उन्मादवन् नृत्यति लोकबाह्यः. Repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna Krishna, Hare Hare Hare, Hare Hare Rama, Hare Rama, Hare Rama, Rama Hare Hare Rama, Rama Rama Rama, Hare Hare. Rama Rama, Hare Hare.